ते द्वे एव यूयं त्रयः तथापि प्रत्यागताः रिक्तं हस्तं किं चिन्तितवन्तः सरदार बहु आनन्दितः भविष्यति साधुवादं दास्यति किम् धिक्कारस्ते हरियो सांभा कियत् पारितोषिकधनं स्थापितं सर्वकारेण मत्कृते पूर्णं पञ्चाशत् सहस्रं श्रुतं पूर्णं पञ्चाशत् सहस्रं पारितोषिकं किमर्थम् इतः पञ्चाशत् योजनानि दूरे ग्रामे यदा बालकः रोदिति तदा माता वदति स्वपिः अन्यथा गब्बर सिंह आगमिष्यति एते भीरवः गब्बर सिंहस्य नाम्नः पूर्णतः धूलीकरणं कृतवन्तः एतस्य दण्डनं भविष्यति सम्यक् भविष्यति कति गुलिकाः सन्ति अत्र कति गुलिकाः षट् सरदार षट् षट् गुलिकाः सन्ति अस्मिन् षट्गुलिकाः जनाः त्रयः बहु अन्यायः एषः समीचीनम् इदानीम् अत्र त्रिषु गुलिकाः अस्ति त्रयं रिक्तम् इदानीम् अहम् एतत् भ्रामयामि कुत्र गुलिका अस्ति कुत्र नास्ति अहं न जानामि